ओम श्री परमात्मने नमः। अथ षोडशोऽध्यायः दैवासुरसम्पद्विभागयोगः। श्री भगवानुवाच, अभयं सत्त्वसंशुद्धिः ज्ञानयोगौ व्यवस्थितिः दानं तमश्च यज्ञश्च स्वाध्यायस्तप आर्जवम् अहिंसा सत्यमक्रोधः त्यागशान्तिरपैशुनं दयाभूतेष्वलोलुप्त्वं माधवं क्षीरचापलं तेजः क्षमादृतिः शौचम् अद्रोः नातिमानिता भवन्ति सम्पदं दैवीम् अभिजातस्य भारत सम्भोतर्भो भिक्मानश्च क्रोधः पारुष्यमेव च अज्ञानं चाभिजातस्य पार्थ सम्पदमासुरीं दैवी सम्पद्विमोक्षाय निबन्धायासुरीमता माश्रुच सम्पदं दैवीम् अभिजातोऽसि पाण्डव त्वौ भूतसर्गौ लोकेऽस्मिन् दैव आसुर एव च दैवो विस्तरक्षप्रोक्तः आसुरं पार्थ मे शृणु प्रवृत्तिं च निवृत्तिं च जनान विदुरासुराः न शौचन्नापि साचारः न सत्यन्तेषु विद्यते असत्यमप्रतिष्ठन्ते जगताहुरनीश्वरम् अपरस्परसम्भूतम् किमन्यत् कामहैतुकम् एतान् दृष्टिमवष्टभ्य नष्टात्मानोऽल्पबुद्धयः प्रभवन्त्युग्रकर्माणः क्षयाय जगतो हिताः काममाश्रित्य दुष्पूरं तम्भमानद्मदान्विताः मोहाद् गृहीत्वा सद्ग्रहान् प्रवर्तन्तेषु चिव्रताः चिन्तामपरिमेयाञ्च प्रलयान्तामुपाश्रिताः कामो भोगपरमाः एतावदिति निश्चिताः आशापाशशक्तैर्बद्धाः कामक्रोधपरायणाः ईहन्ते कामभोगार्थम् अन्यायेनार्थसञ्चयान् इतमद्य मया लब्धम् इमं प्राप्स्ये मनोरथम् इतमस्तीदमपि मे भविष्यति पुनर्धनम् असौ मया हतशत्रुः हनिष्ये चापरानपि ईश्वरो हमहं भोगी सिद्धोऽहं बलवान् सुखी आड्योऽपि जनवान् अस्मि कोऽन्योऽस्ति सदृशो मया यक्ष्ये दास्यामि मोदिष्य विद्यज्ञानविमोहिताः अनेकसिद्धविभ्रान्ता मोहजालसमावृताः प्रसक्ताः भोगेषु पतन्ति नरकेषु च आत्मसम्भावितास्तब्धाः धनमानमदान्विताः यजन्ते नाम यज्ञैस्ते दम्भेनाविधिपूर्वकम् अहङ्कारं बलं दर्भम् कामं क्रोधञ्च संश्रिताः मामात्मपरदेहेषु प्रद्विषन्तोऽभ्य सूयकाः तानघन्विषतः
क्रूरान् संसारेषु नराधमान् क्षिपां यजश्रमशुभान् आसुरीष्वेव योनिषु आसुरीं योनिमापन्नाः मूढा जन्मनि जन्मनि मामप्राप्यैव कौन्तेय ततो यान्त्यधमाङ्गतिम् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोशत कामः क्रोधस्तथा लोभः तस्मादेतत्र यं यजेत् एतैर्विमुक्तः कौन्तेय ततोद्वारैस्त्रिभिर्नरः आचरत्यात्मनः श्रेयः ततो याति पराङ्गतिम् यः शास्त्रविधिमुत्सृज्य वर्तते कामकारतः न स सिद्धिमवाप्नोति न सुखं न पराङ्गतिम् तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यौ व्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुमिहार्हसि ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे दैवासुरसम्पद्विभागयोगो नाम षोडशोऽध्यायः सर्वधर्मान् परित्यज्य मामेकं शरणौ व्रज अहं त्वा सर्वपापेभ्यः मोक्षयिष्यामि माशुचः।